मनस्सर्वोत्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानन्दन्नोतिभिः सनातनाम् ॐ श्रीमहागणपतये नमः रुद्राय नमस्ते रुद्रमण्डप उदोदैषवे नमः नमस्ते सुगन्धने बाहुभ्यामुदे नमः राजेषु सुगतमाशुकं बभूवते तनः सुनासर्षाजातपतजानोरुद्रमण्डय राजे रुद्रशिवाधनूरघोरापापकासने यजानस्तनुवासन्तमुजागिरिसन्धापिचालसेः रामसं गुरुषन्तकश्चे कृतश्रस्तवे शिवाङ्गिरित्यां परमादिकं प्रेत्पुरुषं जगते शिवेन वचराध्यागिरिसाक्षात्कामते शिवानसर्वविद्यपदेत्मकं समना असदे अभ्यवो जगति भक्ताप्रथमोदैभ्यो दशके अकेकस्तसर्वान् सम्भजन् सर्व अस्तजादिधान्यः असव्यस्ताम्रोह रुण उदबभ्रुस्तु मङ्गलः ये क्षेमाहं रुद्रा हरितो दिक्षुश्रुता सकस्रतो वै साहं खेडयेमः असव्योपसर्पदिनीलघ्री भोगिलोहितः उतैनं गोपा अतिसन्नकृतन्तकाप्यः उतैनं